अथ चतुर्विंशोऽध्यायः। मैत्रेय उवाच। विजिताश्वोऽधिराजासीत् पृथुपुत्रपृथुश्रवः यवीयोऽभ्यो ददात्काष्ठा भ्रातृभ्यो भ्रातृवत्सलः हर्यक्षायादिशत्प्राचीं धूम्रकेशाय दक्षिणां प्रतीचिं वृकसंज्ञाय तुर्यां द्रविणसे विभुः अन्तर्धानगतिं शक्राल्लब्ध्वान्तर्ध्यानसंनितः अपत्यत्रयमादत्त शिखण्डिन्यां सुसम्मतं पावकपमानश्च शुचिरित्यग्नयस्पुरा वसिष्ठशापादुत्पन्नः पुनर्योगगतिं गतः अन्तर्धानो नभस्पत्यां हविर्दानमविन्दत य इन्द्रमश्वहर्तारं विद्वानपि न जग्निवान् राज्ञां मृत्युं करादान दण्डशुल्कादिदारुणाम् मन्यमानो दीर्घसत्रव्याजेन विससर्जः तत्रापि हंसं पुरुषं परमात्मानमात्मदृक् यजस्तल्लोकतामाप कुशलेन समाधिना हविर्धानात् हविर्धानी विदुरासूत षट्सुतान् बर्हिषदं गयं शुक्लं कृष्णं सत्यं यदव्रतं बर्हिषत्सु महाभागो हाविर्धानि प्रजापतिः क्रियाकाण्डेषु निष्णातो योगेषु च कुरुद्वः यस्येदं देवयजनमनोयज्ञं वितन्वतः प्राचीनाग्रे कुशेरासीदास्तृतं वसुधातलम् सामुद्रीं देवदेवोक्तामुपयेमे शतद्रुतिम् यां वीक्ष्य चारु सर्वाङ्गीं किशोरीं शुष्कलङ्कृताम् परिक्रमन्ति मुद्वाहे चकमेऽग्निशुकीमिव विबुधा सुरगन्धर्व मुनिसिद्धनरोरगः विजेताः सूर्ययादिक्षु पुणयन्त्यैव नूपुरैः प्राचीनबर्हिषपुत्रः शतधृत्यादशाभवन् तुल्यनामव्रताः सर्वे धर्मस्नाताः प्रचेतसः पित्रादिष्टा प्रजा सर्गे तपसेर्णवमाविशन् 10 वर्षसहस्राणि तपसार्चंस्तपस्पतिम् यदुक्तं पथिदृष्टेन गिरिशेन प्रसीदता तद्वयायन्तो जपन्तश्च पूजयन्तश्च संयताः। विदुर उवाच। प्रचेतसां गिरित्रेण यथासित्पतिसङ्गमः यदुताह हरप्रीतस्तन्नो ब्रह्मन्वदार्थवत् सङ्गमः खलु विप्रर्षे शिवेनेह शरीरिणाम् दुर्लभो मुनयो दद्योरसङ्गाद्यमभीप्सितम् आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे शक्त्या युक्तो विचरते घोरया भगवान् भवः। मैत्रेय उवाच। प्रचेतसः पितुर्वाक्यं शिरसादाय साधवः इषं प्रतीचिं प्रयुस्तपस्या द्रुतचेतसः समुद्रमुपविस्तीर्णमपश्यन् सुमहत्सरः महन्मन इव स्वच्छं प्रसन्न सलिलाशयम् नीलरक्तोत्पलाम्बोज कहलारेन्द्रीवराकरम्
हंस सारसचक्राह्वकारण्डवनिकूजितम् मत्तभ्रमरसोऽस्वर्य हृष्टरोमलताङ्ग्रिपम् पद्मकोशरजो दिक्षु विक्षिपत्पवनोत्सवम् तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरम् विसिस्म्यो राजपुत्रास्ते मृदङ्गपणवाद्यनो तर्ह्येव सरसस्तस्मान्निष्क्रामन्तं सहानुगम् उपगीयमानममरप्रवरं विबुधानुगैः तप्तहेमनिकायाभं शितिकण्ठं त्रिलोचनं प्रसादसुमुखं वीक्ष्य प्रणेमुर्जातकौतुकः स तान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः धर्मज्ञान् शीलसम्पन्नान् प्रीतप्रीतानुवाचः श्रीरुद्र उवाच यूयं वेदीषदपुत्रा विदितं वश्चिकीर्षितम् अनुग्रहाय भद्रं व एवं मे दर्शनं कृतम् यत्परं ब्रह्मसः साक्षात् त्रिगुणाज्जीवसंज्ञितात् भगवन्तं वासुदेवं प्रपन्नः स प्रियो हि मे प्रपन्नः स प्रियो हि मे प्रपन्नः स प्रियो हि मे स्वधर्मनिष्ठः शतजन्मभिः पुमान् विरिञ्चतामेति ततः परं हि माम् अव्याकृतं भागवतोऽथ वैष्णवम् पदं यथाहं विबुधः कलात्यये अथ भागवता योऽयं प्रियास्तभगवान् यथा न मद्भागवतानां च प्रेयानन्योऽस्ति कर्हि चेत् इदं विविक्तं जप्तव्यं पवित्रं मङ्गलं परं निःश्रेयसकरं चापि श्रूयतां तद्वदामि वः मैत्रेय उवाच इत्यनुक्रोशहृदयो भगवानाहतान् शिवः बद्धाञ्जलिं राजपुत्रान्नारायणपरो वचः श्रीरुद्र उवाच जितं त आत्मविद्दुर्य स्वस्तये स्वस्तिरस्तु मे भवताराधसाराद्धं सर्वस्मा आत्मने नमः नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे सङ्कर्षणाय सूक्ष्माय दुरन्तायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो निरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निवृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिषदे नमः नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्ज इषेत्रय्यः पतये यज्ञरेतसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्थवीयसे नमस्त्रैलोक्यपालाय सह ओजोबलाय च अर्थलिंगाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे प्रवृत्ताय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपाकाय
मृत्यवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीडुषेऽहं कृतात्मने चेत आकृतिरूपाय नमो वाचो विभूतये दर्शनं नोति दृक्षूणां देहि भागवतार्चितं रुत्वं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्रावृद्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलाशाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसितापाङ्गमलकैरुपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलम् पुरत्किरीटवलयहारनूपुरमेखलं शङ्खचक्रगदापद्म मालामण्युत्तमर्त्विमत् सिंहस्कन्दत्रिशो बिभ्रत्सौभगग्रीवकौस्तुभं श्रियानपायिन्याक्षिप्तनिकषास्मोरसोल्लसत् पुरारेचकसंविघ्नवलिवल्गुदलोदरं प्रतिसङ्क्रामयद्विश्वं नाभ्यावर्तगभीरया श्यामाशून्यतिरोचिष्णुर्दुकूलस्वर्णमेखलं समचार्वङ्घ्रिजङ्गोरुनिम्नजानु सुदर्शनम् पदाशरत्पद्मपलाशरोचिषा नखद्यविर्णोऽन्तरगं विदुन्वता प्रदर्शयस्वीयमपास्तसाद्वसं पदं गुरो मार्गगुरुस्तमोजुषाम् एतद्रूपमनुज्ञेयमात्मशुद्धिमभिप्सतां यद्भक्तियोगो भयतः स्वधर्ममनुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वाराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तं दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत्पादमूलं विना बहिः यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन्वीर्यशौर्यविस्फुर्जितब्रुवा क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः क्षणार्धेनापि तुलये न स्वर्गं न पुनर्भवम् भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः अथानगाङ्ग्रेस्तव कीर्तितीर्थयोरन्तर्बहिस्नानविधूतपाप्मनाम् भूतेष्वनुक्रोशसुसत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एष नस्तव
न यस्य चित्तं बहिरर्थविभ्रमम् तमो गुहायां च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र ते गतिम् यत्रेदं यज्यते विश्वं विश्वस्मिन्नो भाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतम् यो माययेदं पुरुरूपया सृजत् विवर्ति वो यक्षपयत्यविक्रियः यद्भेदबुद्धिः सदिवात्मदुस्तया तमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः सार्वयन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितम् वेदे च तन्त्रे च त एव कोविदः तमेक आद्यः पुरुषः सुप्तशक्तिस्तया रजःसत्त्वतमो विभिद्यते महानहं खं मरुदग्निवार्धरः सुरर्षयो भूतगणा इदं यतः सृष्टं सुशक्त्येदमनुप्रविष्टश्चतुर्विधं पुरमात्मांशकेन अथो विदुस्तं पुरुषं सन्तमन्तर्भुङ्क्ते ऋषिकेर्मधुसारगं यः स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः भूतानि भूतैरनुमेयतत्त्वो घनावलिर्वायुरिवाविषह्यः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसम् त्वमप्रमत्तः सहसा बिभद्यसे क्षुल्लेलिहानो हिरिवाकुमन्तकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेवमानव्ययमानकेतनः विशङ्कयास्मद्गुरुरर्चति स्म यत् विनोपपत्तिं मनवश्चतुर्दश अथ त्वमसि नो ब्रह्मन् परमात्मन् विपश्चिताम् विश्वं रुद्रभयध्वस्तमकुतश्चिद्भयागतिः इदं जपदभद्रं वो विशुद्धा नृपनन्दनः स्वधर्ममनुतिष्ठन्तो भगवत्यर्पिताशयः त्वमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृणन्तश्च ध्यायन्तश्च सकृद्धरिं योगादेशमुपासाद्य धारयन्तो मुनिव्रतः समाहितदयः सर्व एतदभ्यसतादृतः इदमाह पुरास्माकं भगवान् विश्वसृक्पतिः भृग्वादिनामात्मजानां शुश्रूक्षताम् ते वयं नोदिताः सर्वे प्रजासर्गे प्रजेश्वरः अनेन ध्वस्ततमसः शुश्रूक्ष्मो विविधः प्रजाः
अथेदं नित्यदा युक्तो जपन्नवहितः पुमान् अचिरात् श्रेय आप्नोति वासुदेवपरायणः। श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परम्। सुखं तरति दुष्पारं ज्ञाननोर्व्यसनार्णवम्। य इमं श्रद्धया युक्तो मद्गीतं भगवस्तवम् हरीयानो दुराराध्यं हरिमाराधयत्यसौ। विन्दते पुरुषो मुष्माद्यद्यदिच्छत्य सत्वरम् मद्गीतगीतात् सुप्रीतात् श्रेयसामेकवल्लभात्। इदं यः कल्य उत्थाय प्राञ्जलिः श्रद्धयान्वितः शृणुयात् श्रावयन्मर्त्यो मुच्यते कर्मबन्धनैः। गीतं मयेदं नरदेवनन्दनः परस्य पुंसः परमात्मनस्तवम्। जपन्त एकाग्रदयस्तपो महच्चरद्वमन्ते तत आप्स्यते स्थितम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रगीतं नाम 24 अध्यायः।